నమస్కారం. విత్ లాట్స్ ఆఫ్ ఎమోషన్స్ అండ్ ఎక్సైట్మెంట్ ఐఎమ్ సీయింగ్ యూ టుడే ఆఫ్టర్ ఫినిషింగ్ ది మహాలయ పక్ష ఆశీర్వాద బై మోర్ దెన్ 100 వేదిక్ స్కాలర్స్. వాట్ అన్ ఈవెంట్! ఫస్ట్ ఆఫ్ ఆల్ ఐ వుడ్ లైక్ టు థ్యాంక్ మెనీ ఆఫ్ అవర్ వ్యూయర్స్ ఫార్ ఆథరైజింగ్ మీ టు పెర్ఫార్మ్ దర్ సక్రిన్ మహాలయ శ్రాద్ధం ఆన్ దర్ తిథి అండ్ మహాలయ అమావాస్య తర్పణం ఆన్ 14th October 2023. ది ప్లేస్ వాస్ ఫిల్డ్ విత్ యువర్ పితృస్ డ్యూరింగ్ దిస్ పక్ష అండ్ ఐ వాస్ ఏబుల్ టు ఇన్వోక్ దెమ్ ఇన్వైట్ దెమ్ విత్ లాట్స్ ఆఫ్ రెస్పెక్ట్ అండ్ సాటిస్ఫై దెమ్ విత్ యువర్ ఆఫరింగ్స్ దక్షిణ అక్షత తిల అండ్ వాటర్. దిస్ హెస్ బీన్ కొరాబరేటెడ్ డైలీ వెన్ వీ ఆఫర్ ది రైస్ పిండ ఇన్ ది టెరస్. మోర్ దెన్ 10 to 15 crores కమ్ డైలీ అండ్ ఈట్ ఇట్ వితౌట్ లీవింగ్ వన్ రైస్ ఆర్ తిల. డ్యూరింగ్ దిస్ అమావాస్య డే యూ షుడ్ బిలీవ్ more than 40 to 50 crores came and sit in the terrace area to eat the rice ball, that is the pinda. I was very much satisfied with my karma and the mantras when we offer to your pitrus to their fullest satisfaction during this paksha. In the evening we requested many Vedic scholars from Rigveda, శుక్లయజుర్వేద, కృష్ణయజుర్వేద, సామవేద, అథర్వవేద టు కమ్ అండ్ గ్రాంట్ దర్ బ్లెస్సింగ్స్ అండ్ అక్సెప్ట్ అవర్ దక్షిణ అండ్ దాన టు కంప్లీట్ దిస్ ఈవెంట్ సక్సెస్ఫుల్లీ. దే హ్యావ్ కన్సిడర్డ్ అవర్ రిక్వెస్ట్ అండ్ కేమ్ ఫ్రమ్ డిఫరెంట్ డిస్ట్రిక్ట్స్ టు అవర్ ప్లేస్. యూ హ్యావ్ గివెన్ ఎనఫ్ ఐటమ్స్ టువర్డ్స్ దాన లైక్ రైస్, దాల్, ఘీ, ధోతి, వీట్ ఫ్లవర్ ఎక్సెట్రా ఎక్సెట్రా బై కమింగ్ పర్సనల్లీ టు అవర్ ప్లేస్ ఆర్ త్రూ ఈ కామర్స్ పోర్టల్స్. యూ హ్యావ్ ఆల్సో గివెన్ ఎనఫ్ మనీ టువర్డ్స్ దక్షిణ టు బీ ఆఫర్డ్ టు ది వేదిక్ పండిట్స్. ఇన్ దిస్ అకేషన్ ది డీడ్ ఆఫ్ వన్ పర్సన్ నేమ్డ్ లక్ష్మీషా to be appreciated. He personally came and delivered 40 bags of provisions and dhoti with dakshina to be offered to 40 Vedic scholars. In fact, I have not seen him. So, I called him to this event so that we can see. But he could not come and sent his brother to this event, and I have requested him to distribute the items to the Vedic scholars. Another person is Mr. Hemant Kumar from Doddabellapur, who sent one pack of provision with one set of gold nose ring. This was offered to one Yajurveda Ganapatikal who is having a girl child. Many people participated in this event by extending their support financially to their capability to satisfy their pitrus. In this juncture, I would like to thank all the Vedic scholars who have accepted our request and offerings during the Mahalaya Amavasya day. We need their blessings by way of Vedic mantras and swasti vachanas. No doubt you have by your deed extracted the punya from them. In other words, you have milked the punya from them by offerings dakshina and dana in this very auspicious day. In fact, the Vedic scholars may have to perform 1008 gayatri japa to regain their lost punya back. During this paksha,
many of you told me that you wanted to do this dakshina and dana on a consistent basis, that is on a monthly basis. In case you wish to offer the dana items like rice, dal, wheat, ghee, dhoti, etc. and dakshina to the Vedic scholars on a monthly basis, please contact the number and email mentioned below. We will see you in another event. Thank you. Namaskaram. Now, blessings from Rigveda Pandits. Asya vamasya palitasya hotuspasya bhyana madhyamo astyashnaha trudeyo bhyana dhrutavrishtho asyatra vrushyam vishpadim saptaputram saptayam yandirathame ka chakrame ko aswa vahati saptanama त्रिनाभिचक्रमजरामनर्वैयत्रेमा विश्वाभुवनाधीतस्थोः इमं रथमधिये सप्तदस्थः सप्तचक्रं सप्तवाहन्त्यश्वाः सप्तस्वसारो अभिसन्ना वन्दे यत्र गवान्निहिता सप्तनाम गोदादर्श प्रथमं जायामानमस्तन्वन्तय्यदा नस्ता बिभर्ते भोम्या असुरसुरात्मा क्वस्मित् को विद्वान् समुपाघात् पृष्टो मे तत् पाकः पृच्छामि मनसा वेदानं देवानामेन निहिता पदानि वत्से हष्टये धे सप्तदन्तोन्विदग्निरे कवयवो तवा अचेकित्वाञ्चिकितुषश्चित्र कवेन् पृच्छामि विद्महेन विद्वान् वियस्तस्तम्भषडि महारजां सजस्य रूपे किमपि स्विदेकम् इह प्रावीतु यदि भङ्गवेधास्य वामस्य निहितं पदं मेः शीर्ष्णः क्षीरन्दुक्रते गावो अस्य बभ्रिम्बसाना उरकं पदापोः माता पितरा मृत आबाधीत्यग्रे मनसा संहिजग्मे सावे भत्सुर्गर्भारसा निविद्धा नमस्वन्द्वरितोपभाकमेयोः युक्ता माता सेद्धुरि दक्षिणाया अतिष्ठद्गर्भो वृजने स्वन्तः अमी मेद्वत्सो अनुगामावश्यद्विश्वरूप्यम् ऋषयो जानेषु तिस्रो मातृस्त्रीन् पितृन्विभ्रदेका ऊर्ध्वस्तस्थो नेमलक्लापयन्ते मन्त्रयम् ते दिवो अनुष्य वृष्टे विश्वविदम् वाचमविश्वविन्वान् द्वादशारण्य हि तज्जरायवर्वर्ति चक्रम् वरित्यामृतस्य आपुत्राग्नेऽपि सुनासो अत्र सप्तशतानि विंशतिश्चादस्थोः पञ्चापादम् पितरम् द्वादशाकृतिम् दिव आहुः परे अर्धे पुरीशिनम् अर्धे मे अन्य उपारे विलक्षणम् सप्तचक्रे शलार आहुरर्पितम् पञ्चारे चक्रे पारिवर्तमाने तस्मिन्नातस्थुर्भुवनानि विश्वा तस्य नाक्षस्तप्यते भूरि भारः सना देवनशीर्यते सनाभिः सनेऽपि चक्रमजरम् विवामृतमुत्थानायाम् दशा युक्ता वाहन्ते सूर्यस्य चक्षोरजा शैत्यावृतम् तस्मिन्नार्पिता भुवनानि विश्वा साकम् जानाम् सप्तथा बाहुरे कजम् शलिध्यमार्षायो देवजा इति वेदामिष्टानि विहितानि धामशस्थात्रे रेदन्ते कृतानि
ृच्छामि त्वा परमन्दं पृथिव्या
पृथिव्याः पृच्छामि यत्र भुवनस्य नाभेः पृच्छामि त्वा विष्णो अश्वस्य पृच्छामि वाचः परमं व्योम इयं मे दिः परो अन्तः पृथिव्या अयं यज्ञो भुवनस्य नाभेः अयं सोमो विष्णो अश्वस्य रेतो ब्रह्मायं वाचः परमं व्योम सप्तार्धा गर्भा भुवानस्य रेतो विष्णोस्तिष्ठन्य प्रदिशा विधर्मणि तेधेति भर्मना सा देवी पश्चितः परिभुवः परिभवन्ति विश्वताः नगरीयानामि यदि वेदमस्मि निन्यः सन्नद्धो मना साचरामि यदामागन्मथमजारतस्यादिद्वाचो अश्नु मे भागमस्याः अपां प्राङ्गेति स्वधया गृभीतो मर्त्यो मर्त्येनासयोनिः काशस्वन्ताभिशोचेना वियन्तान्या अन्यं चेत्युर्नचक्युरन्यम् ऋचो अक्षरे परमेभ्यो मन्यस्मिन् देवा यस्तन्न वेद किमृचा कारिष्यति यदित्तद्विरुस्त इमे समासते श्रूयवशात् भगवतेः भूया अथो वयं भगवन्तः स्याम अध्यतृणामग्ने विश्वदानीं पिबा शुद्धमोदकमाचरन्ति गौरीर्मीमाय सलिलानि तक्षत्येकापदी द्विपदी सा चतुष्पदी अष्टापदी नवापदी बभूषे सहस्राक्ष परमे व्योमन्ये तस्याः समुद्राधिरिक्षार्थिकेन जीवन्ति प्रतिशश्चतस्रः ततः अक्षरत्यक्षरम् तद्विश्वमुपजीवति सकमयम् धोममारादपश्यम् विशोपदा परयेन वारेण उक्षाणम् वृष्णेमवदन्तवीरास्तानि धर्माणि प्रथमान्यासन् त्रयः केशिनार्दुता विचक्षते संवत्सरे वा पथ एकाधेषाम् विश्वमेको अभिदत्ते सचेभिर्धाजरेकस्य लोकम् चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणाः गुहात्रीणि निहितानेङ्गायन्ति तुरीयम् वाचो मानुष्या वदन्ति इन्द्रम् मित्रम् वरुणमग्निमाहुरथो दिव्यः सोमर्ण करुत्माने एकम् सद्विप्रा बहुधा वदन्त्यग्नियमम् मातरिष्वाणबाहुः कृष्णम् नियानम् भराजः सुपर्णा अपोमसानादिवमुत्पादन्ते कापावृत्रम् सदा नादृतस्यादिद्धृतेन पृथिवेऽप्युच्यते द्वादश प्रथयश्चक्रमे कन्त्रीणि नभ्यानिक उदच्चीकेत तस्मिन् साकन्त्रे शतानशङ्कवोऽर्पिता षष्ट्यर्न चाला चलासाः यस्ते स्तनश्च शयो यो मा यो भोर्येण विश्वापुष्यासि भार्याणि यो रत्नधा वा सुवेद्य स्वरत्न सरस्वतितमिह धाता वेगः यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः समानमेतदो जगमुच्चैत्यवचाभिः भूमिम् पर्जन्यादिवम् जिन्वन्त्यग्नयाः दिव्यम् सोपर्णम् वाय सम्भ्रान्तामपाङ्गर्भम् दर्शदमोषाधीना अभीपतो वृष्टिभिस्तर्पयन्तम् सरस्वन्तमवासे जोहवीमि ॐ
चत्वारि वाक् वाक् चत्वारि वाक् परेमिता परेमिता वाक् चत्वारि वाक् परेमिता वाक् परेमिता परेमिता वाक् वाक् परेमिता पदानि पदानि परेमिता वाक् वाक् परेमिता पदानि परेमिता पदानि पदानि परेमिता परेमिता पदानि तानि तानि पदानि परेमिता परेमिता पदानि तानि पदानि तानि तानि पदानि पदानि तानि विदुर्विदुस्तानि पदानि पदानि तानि विदुः विदुर्विदुस्तानि तानि विदुर्ब्राह्मणा ब्राह्मणा विदुस्तानि तानि विदुर्ब्राह्मणा ब्राह्मणा ब्राह्मणा विदुर्विदुर्ब्राह्मणा ये ब्राह्मणा विदुर्विदुर्ब्राह्मणा ये भागे ब्राह्मणो देवता ब्राह्मण प्रसादात् सकल साम्राज्याभिवर्धनमश्नुते तेन सर्वान् दिशं जयते सोमेन राज्ञा सर्वा दिशो जयति य एवं वेद तासामेषा परा भवति तस्यैषा परा भवति तस्योत्तरा भूयसे शुभवचनाय महीयते धान्यं धनं पशुं बहुपुत्र लाभं शतसंवत्सरं दीर्घमायुः हरिः ॐ
on your behalf, I am taking the blessings from the Vedic Pandits. Blessings from Shukla Yajurveda Kanvashaka Pandits. Yeah.
tasma arangama mavoyasya kshaya yadinvacha apo janaya dhajanaha yoshyandhe randalek chakya shandhe prasili shandhe ravashyandhe roja dhayashyandhe vanaspada yashyandhe shyandhe reva shandhe Shosha sarvani bhotani samikshantam Mitrasya hanjak shosha sarvani bhotani samikshe Mitrasya jak shosha samikshamahe Anyagyaste aspatta bandhetaya pavako astabhyakya shivobhava Namaste asto vidyote namaste stanahittave Namaste bhagavannasto yadasvasamihase Shuddhamapapavidham Kavirmanishiparibhos
vidyamupasate tato bhoya ivate tamoyavo vidyaya agyarata anya deva hur vidyaya anyada ahura vidyaya videshasya madhira anaye rastadveda dakshire vidyancha vidyancha yastatve dobhayagya saha avidyaya mrityam jetva vidyaya mritam ashnute andhanta vahpravesham jaye sambhogi mupasate tato bhoya ivate tamoya vusambhotya agyarata yastatve dobhayagya saha vinashena mrityam jetva sambhotya mritam ashnute hiranmayena patrena satyasya pihitam mukham tattvam bhoshanna pavena satya dharmaya drishtaye paramani dhamani dhamani paramani yaya paramani dhamani dhamani paramani ya विश्वकर्मन् मध्यमाया मध्यमा विश्वकर्मन् मध्यमा विश्वकर्मन् विश्वकर्मन् मध्यमा मध्यमा विश्वकर्मन् भूतोत विश्वकर्मन् मध्यमा मध्यमा विश्वकर्मन् भूत विश्वकर्मन् भूतोत विश्वकर्मन् विश्वकर्मन् भूते मे भूत विश्वकर्मन् विश्वकर्मन् भूते मा विश्वकर्मन् इति विश्व कर्मन् भूते मे भूतो ते मा शिक्षा सगद्भ्यः सगद्भ्यः शिक्षा शिक्षा सगद्भ्यो हविषि हविषि सगद्भ्यः शिक्षा शिक्षा सगद्भ्यो हविषि सगद्भ्यो
हविषि हविषि सखिभ्यः सखिभ्यो हविषि स्वधाव स्वधावो हविषि सखिभ्यः सखिभ्यो हविषि स्वधावः सखेभ्य इति सखेभ्यः हविषि स्वधाव स्वधावो हविषि हविषि स्वधाव स्वयज्ञ स्वयज्ञ स्वधावो हविषि हविषि स्वधाव स्वयम् स्वधाव स्वयज्ञ स्वयज्ञ स्वधाव स्वधाव स्वयज्ञस्व यजस्व स्वयज्ञ स्वधाव स्वधाव स्वयज्ञस्व स्वधाव इति स्वधावः स्वयज्ञस्व यजस्व स्वयज्ञ स्वयज्ञस्व धन्वम् धन्वै यजस्व स्वयज्ञ स्वयज्ञस्व धन्वम् धन्वम् तन्वै यजस्व यजस्व तन्वम् वृधानो वृधानस्तन्वै यजस्व यजस्व तन्वम् वृधानः वृधान वृधानस्तन्वम् तन्वम् वृधानः धान इति वृधानः विमना विमना विश्वकर्मा विश्वकर्मा विमना आदा विमना विश्वकर्मा विश्वकर्मा विमना आदा विश्वकर्मेति विश्वकर्मा विमना आदा विमना विमना आद्विहाया विहाया आद्विमना विमना विधाता परमो तोत परमा विधाता विधाता परमो परमोतोत परमा परमोत सन्द्रक् सन्द्रगुत परमा परमोत सन्द्रक् सन्द्रक् सन्द्रगुतोत सन्द्रक् सन्द्रगिति सन्द्रक् तेषामिष्टानि तेषां तेषामिष्टानि सज्ञसमिष्टानि तेषां तेषामिष्टानि इष्टानि सज्ञासमिष्टानि इष्टानि समिशेषासज्ञानि समिशेषासज्ञासमिषामदन्ति मदन्ति शासज्ञासमिषामदन्ति मदन्ति मदन्ति शेषा मदन्ति यत्र यत्र मदन्ति शेषा मदन्ति यत्र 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 मदन्ति मदन्ति यत्र सप्तऋषेन् सप्तऋषेन् यत्र मदन्ति मदन्ति यत्र सप्तऋषेन् यत्र सप्तऋषेन् सप्तऋषेन् यत्र यत्र सप्तऋषेन् परः परः सप्तऋषेन् यत्र यत्र सप्तऋषेन् परः सप्तऋषेन् परः परः सप्तऋषेन् सप्तऋषेन् पर एकमेकम् परः सप्तऋषेन् सप्तऋषेन् पर एकम् सप्तऋषेनिति सप्त ऋषेन एकमेकम् परः पर एकमाहुराहुरेकम् परः पर एकमाहुः एकमाहुराहुरेकमेकमाहुः आहुरित्याहुः कहोणः कौशीलगेयः प्रच्छयाज्ञवल्केति होवाच यदेव साक्षादपरोक्षात् ब्रह्मया
पच्येत्येदं वै समात्मानं विदित्वा ब्राह्मणा पुत्रैषणायाश्च मित्रैषणायाश्च लोकैषणायाश्च व्यर्थायाथ भिक्षाचर्यं चरन्ति या केव पुत्रैषणा सा वित्तैषणा या वित्तैषणा सा लोकैषणो भे भवतस्तस्मात् ब्राह्मणः पाण्डित्यं निर्विद्य बाल्येन निष्ठासेत् बाल्यं च पाण्डित्यं च निर्विद्यातमनिरमौनं च मौनं च निर्विद्यात ब्राह्मणः स ब्राह्मणः केन स्यात् येन स्यात् तेने दृशने वातोऽन्यदार्थं ततो धरुणा धत्यासि धरणि आयुषे त्वावच्चासे त्वा कृष्ये त्वा क्षेमाय त्वा ॐ वस्मिन्द्रराम पुनर्ब्रह्माणो वसुनीतयग्नैः हृदयरक्तं धन्वं मध्ये स्वसत्या सन्देयामानस्य कामा स्वाहा. Blessings from Krishna Ayurvedic Pandits. कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आन शृण्वन् ज्योतिभिः सीदसादनम् देवी सरस्वती बाजेभिर्वाजिनीवती धीनामवित्र्यवतु बृहतः पर्वदादा सरस्वती यजदागन्तु यज्ञम् हवन् देवी जुजुषाणा घृता चेषग्मान्नो वाचमुषति शृणोतु ॐः प्रथमं मनस्तत्त्वाय सविता धियः अग्निं ज्योतिर्निचाय पृथिव्या अध्याभरत् युक्त्वा यमनसा देवान् सुवर्यतो धिया दिवम् बृहज्योतिः करिष्यतः सविता प्रसुभातितान् युक्तेन मनसा वयम् देवस्य सवितुः सवे स्वर्गेयाय शक्त्यै युञ्जते मन उत युञ्जते धियो विप्राभिप्रस्य बृहतो विपश्चितः विहोत्रादधे वयुना विदेकयिन्मही देवस्य सवितुः परिष्टुतिः युजे वाम् ब्रह्म पूर्व्यम् नमोभिर्विश्लोकायन्ति पच्छे वसूराः
शृण्वन्ति विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्ययज्ञयुर्देवा देवस्य महिमानमर्चतः यः पार्थिवालिमिममे स एकशोरजागुंसि देवः सविता महित्वनाम् देव सवितः प्रसुभयज्ञम् प्रसुभयज्ञपतिम् भगाय दिव्यो गन्धर्वः केतपोः केतन्नः पुनातु वाचस्पतिर्वाच मध्यस्वदातिनः इमन्नो देव सवितर्यज्ञम् प्रसुभते वायुवगुम् सखिवितगुम् सत्राजितम् धनजितगुम् सुवर्जितम् स्तोमगुम् समर्थय गायत्रेण रथन्तरम् बृहद्गायत्रवर्तने देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् भूष्णो हस्ताभ्याम् गायत्रेण छन्दसा ददे गिरस्वदभ्रिरसि नारिरसि सधस्थादग्निम् पुरीष्यमङ्गिरस्वदाभरत्रैष्टुभेदत्वा छन्दसारदेङ्गिरस्वद्बभ्रिरसि नारिरसि त्वया भयगुम् सधस्थ आग्निगुम् शके मखनितुम् पुरीष्यम् जागदेन त्वा छन्दसारदेङ्गिरस्वद्धस्त आधाय सविता बिभ्रदभ्रिगुम् हिरण्ययीम् तया ज्योतिरजस्रमिदग्निम् खात्वेन आभरानुष्टुभेन त्वा छन्दसा ददेङ्गिरस्वते इमामगृह्णन्वशनामृतस्य पूर्व आयुषि विदथेषु कव्या तया देवाः सुतमापभूवरुरथस्य सामम् शरमारपन्ति ्रभवरिष्ठा मनुसंवतम् दीर्विते जन्म परममन्तरिक्षेणाभिः पृथिव्यामधियोनिः युञ्जाधागुम् रासभयुगमस्मिन् यामे वृषण्वसो अग्निम् भरन्तमस्मयुम् योगे योगे तपस्तरम् वाजे वाजे हवामहे सखाय इन्द्रभूतये क्रतोर्भन्नेक्यवक्रामन्नशस्ते रुद्रस्य गाणपत्यान्मयो भूरेः उर्वन्तरिक्षमन्विः स्वस्ति गव्योतिरभयानि कृण्वन् ओष्णा सयुजा सह पृथिव्या सहस्थादग्निम् पुरेष्यमङ्गिरस्वदच्छे भोग्निम् पुरेष्यमङ्गिरस्वद्भरिष्या भोग्निम् पुरेष्यमङ्गिरस्वद्भरामः अन्वग्निरुषसामग्रमक्षदन्महानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मीरनुद्यावा पृथिवी आततान आगत्य वाद्यध्वनः सर्वा मृधो विधूनुते अग्निगुम् सदस्थे महति चक्षुषा निजिकीषते आक्रम्य वादिम् पृथिवीमग्निमिच्छरुचा त्वम् भूम्या भृत्वाय नो ब्रूहयतः खनामदम् वयम् द्योस्ते पृष्ठम् पृथिवी सधस्थमात्मान्तरिक्षगुम् समुद्रस्ते योनिः दीक्षाय चक्षुषा त्वमभितिष्ठवृतन्यतः उत्क्राममहते सौभगायास्मादास्थानाद्रविणोदावाजिन् वयज्ञस्यामसुमतौ पृथिव्या अग्निम् खनिष्यन्त उपस्थे अस्याः ऋतक्रमे द्रविणोदावाज्यर्वाकः स लोकगुम् सुकृतम् पृथिव्याः तदखनेम सुप्रतीकमग्निगुम् सुपोरुहाणा अधिनाग उत्तमे अपो देवीरुपसृजमधुमलीर यक्ष्माय प्रजाभ्यः
तासागरस्थानादुज्जिहतामोषधयस्सु पिप्पलाः जिगर्म्यग्निम् मनसा घृतेन प्रतिक्षन्तम् भुवनानि विश्वा पृथुन्तिरश्चा वयसा बृहन्तम् व्यजिष्ठमन्नगौरभसंविधानम् आत्वा जिघर्म्य वचसा घृतेन रक्षसा मनसा तज्जुषस्व मर्यश्रीस्पृहयद्वर्णो अग्निर्नाभिमृशे तदुभाजलहृषाणः परिवाजपदि कविरग्निरहव्यान्यक्रमीत् दधद्रत्नानि दाशुषे परित्वाग्ने पुरम् वयम् विप्रगुम् सहस्य धीमहि धृतद्वर्णम् दिवे दिवे भेत्तारम्भङ्गुरावतः त्वमग्भेद्युभिस्त्वमाशुषुक्षणिस्त्वमध्यस्त्वमश्मनस्परि त्वम् वनेभ्यस्त्वमोषधेभ्यस्त्वम् नृणाम् नृपदे जायसे शुचिः देवस्य त्वा सवितुः प्रथमे शिरोर्बाहुभ्याम् पूष्णः स्वाभ्याम् सधस्थे किम् पुरीष्यमङ्गिरस्वत्खनामि ज्योतिष्मन्दम् त्वाग्ने सुप्रतीकमजस्रेण भानुनादीत्यानम् शिवम् प्रजाभ्यो हिगुम् सन्दम् पृथिव्याः सधस्थे किम् पुरीष्यमङ्गिरस्वत्खनामि अपाम् पृष्ठमसि सप्रथा उर्भग्निम् भरिष्यदपरावपिष्ठम् वर्धमानम् महा च पुष्करम् दिवो मात्रया वरिणा प्रथस्व शर्म च स्थो वर्म च स्थो अच्छिद्रे बहुले उभे व्यजस्वति संवसाथाम् भर्तमग्निम् पुरीष्यम् संवसाथागुंसु भर्विदा समीची पुरसात्मना अग्निमन्तर्भरिष्यन्ति ज्योतिष्मन्तमजस्रमित् पुरीष्योति विश्वभराः अथर्वा त्वा प्रथमो निरमन्थलग्ने त्वामग्ने पुष्करादध्यथर्वा निरमन्थता मूर्ध्वा विश्वस्य वाघतः प्रभुत्वादध्यम् ऋषिः पुत्ररीधे अथर्वणः वृत्रहणम् पुरन्दरम् तमुत्वा पाक्षो वृषा समेधे दस्युहन्तमम् धनञ्जयकुम् रणे रणे श्रीरहो तस्वौ लोके चिकित्वा साधया यज्ञकुम् सुकृतस्य योनौ देवावीर्देवान् हविषाय जास्यज्ञे बृहद्ययमानेव योधाः निहोताहोत्रशतने विदानस्त्वेषोऽ दिवागुम् असदत्सु दक्षः अलब्धव्रतप्रमगर्वसिष्ठः सहस्रम् भरश्युजिह्वो अग्निः सगुंसीदस्व महागुम् असि शोचस्व देव वीतमः विधूममग्ने अरुषम् मियेभ्य सृज प्रशस्तदर्शतम् जलिश्वाहिदेन्यो अग्रे अह्नागुम्भितो हितेष्वरुषोपनेषु दमे दमे सप्तरत्ना तथा नो निर्होता निशसादाय जीयान् सन्ते वायुर्मातरिष्वा तथा भूत्ताणायै हृदयद्विरिष्टम् देवानायश्चरति प्राणसेन तस्मै च देवि मषडस्तु तुभ्यम् सुजातो ज्योतिषा सह शर्म परोथमासदः सुवः वासो अग्ने विश्वरूपगुम् संव्ययस्व विभावसो उदुतिष्ठस्वध्वरावानो देव्या कृपा दृशे च भासा बृहता सुषुक्मनिराज्ञेया हि सुषस्तिभिः ऊर्ध्वपूषण ऊतये तिष्ठा देवो न सविता ऊर्ध्वो वाजस्य सनिता यदन्तिभिर्वाघद्भिर्विह्वयामहे स जातो गर्भो असियोदस्योरग्ने चारुर्विभृत ओषधीषु च
शिशुः परितमागस्य तः प्रमातृभ्यो अधिकनिक्रदद्वाः स्थिरो भवभीद्वङ्ग आशुर्भवभाज्यर्वन् पृथुर्भवसुजधस्त्वमग्रे पुरीशवाहनः शिवो भव प्रजाभ्यो मानुषेभ्यस्त्वमङ्गिरः माद्यावा पृथिवी अभिशूषुचो मान्तरिक्षम् मा वनस्पतीन् रैतु बालीकनिक्रदन्नानद्रासभः पत्वा भरन्नग्निम् पुरेश्यम् मा पाद्यायुषः पुरा रासभो वाङ्कनिक्रदत्सुयुक्तो वृषणारथे सवामग्निम् पुरेश्यमाशुर्दूतो महाधितः वृषाग्निम् वृषणम् भरन्नपाम् गर्भवम् समुद्रियम् अग्नायाहि वीतयऋतम् सत्यम् ओषधयः प्रतिगृह्णे आग्निमेतगुम् शिवमायन्तमभ्यत्र युष्मान् यस्यन्विश्वामदेरतेर्निषेदन्नो अवधुर्मतिगुम्हनत् ओषधयः प्रतिमोदध्वमेदम् पुष्पावते सुविप्पलाः अयम् नो गर्भरत्वयः प्रत्नगुम् सहस्रमासरत् पन्थानस्त्रे जे जे त्रे पन्थानः परे पन्थानः पन्थानस्ते ते पन्थानः सवितः सवितः पन्थानस्ते ते पन्थानः सवितः पन्थानः सवितः सवितः पन्थानः पन्थानः सवितः पूर्व्यासः पूर्व्यासः सवितः पन्थानः पन्थानः सवितः पूर्व्यासः सवितः पूर्व्यासः पूर्व्यासः सवितः सवितः पूर्व्यासो रेणवो रेणवः पूर्व्यासः सवितः सवितः पूर्व्यासो रेणवः पूर्व्यासो रेणवो रेणवः पूर्व्यासः पूर्व्यासो रेणवो वितथा वितथा रेणवः पूर्व्यासः पूर्व्यासो रेणवो वितथा रेणवो वितथा वितथा अरेणवो रेणवो वितथा अन्तरिक्षेऽन्तरिक्षे वितथा अरेणवो रेणवो वितथा अन्तरिक्षे वितथा अन्तरिक्षेऽन्तरिक्षे वितथा वितथा अन्तरिक्षे वितथा इति वि तथाः अन्तरिक्षरित्यन्तरिक्षे ते भिर्नो नस्ते भिस्ते भिर्नो अद्याद्य नस्ते भिस्ते भिर्नो अद्य अद्याद्यनो नो अद्य पथिभिः पथिभिरद्यनो नो अद्य पथिभिः अद्य पथिभिः पथिभिरद्याद्य पथिभिः सुगेभिः सुगेभिः पथिभिरद्याद्य पथिभिः सुगेभिः पथिभिः सुगेभिः सुगेभिः पथिभिः पथिभिः सुगेभिरदेभिः पथिभिः सुगेभिरगच्छ पथिभिरिति पथि सुगेभिरक्षरक्षसुगेभिः सुगेभिरक्षा च रक्षसुगेभिः सुगेभिरक्षा च सुगेभिरिति सुगेभिः रक्षा च रक्षरक्षा च नो नश्च रक्षरक्षा च नः च नो नश्च च नो अध्यधिनश्च च नो अधि नो अध्यधि नो नो अधि चचारितो नो अधि च अधि चचाध्यधि च देव देवचाध्यधि च देव च देव देव च च देव ब्रूहि ब्रूहि देव च च देव ब्रूहि देव ब्रूहि ब्रूहि देव देव ब्रूहि ब्रूहिर्ब्रूहि नमोऽग्नये नमो नमोऽग्नये पृथिवीक्षिते पृथिवीक्षिते अग्नये नमो नमोऽग्नये पृथिवीक्षिते अग्नये पृथिवीक्षिते पृथिवीक्षिते अग्नये अग्नये पृथिवीक्ष
ಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಪೃಥಿವೀಕ್ಷಿತೆ ಜ್ಞಜೇ ಜ್ಞಜೇ ಪೃಥಿವೀಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಪೃಥಿವೀಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಪೃಥಿವೀಕ್ಷಿತೆ ಪೃಥಿವೀಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಪೃಥಿವೀಕ್ಷಿತೆ ಪೃಥಿವೀಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಪೃಥಿವೀಕ್ಷಿತ ಇತಿ ಪೃಥಿವೀಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮಾ ಅಸ್ಮೈ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮೈ ಲೋಕಸ್ಪೃತ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮಾ ಅಸ್ಮೈ ಲೋಕಂ ಲೋಕಮಸ್ಮೈ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯಾಸ್ಮೈ ಲೋಕಂ ಲೋಕಮಸ್ಮೈ ಯಜಮಾನಾಯ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯಾಸ್ಮಾ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ದೇಹಿ ದೇಹಿ ಯಜಮಾನಾಯಾಸ್ಮಾ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ದೇಹಿ ಯಜಮಾನಾಯ ದೇಹಿ ದೇಹಿ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯ ದೇಹಿ ನಮೋ ನಮೋ ದೇಹಿ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯ ದೇಹಿ ನಮಃ ದೇಹಿ ನಮೋ ನಮೋ ದೇಹಿ ದೇಹಿ ನಮೋ ವಾಯವೇ ವಾಯವೇ ನಮೋ ದೇಹಿ ದೇಹಿ ನಮೋ ವಾಯವೇ ನಮೋ ವಾಯವೇ ವಾಯವೇ ನಮೋ ನಮೋ ವಾಯವೇ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ವಾಯವೇ ನಮೋ ನಮೋ ವಾಯವೇ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ವಾಯವೇ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ವಾಯವೇ ವಾಯವೇ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ವಾಯವೇ ವಾಯವೇ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಅಂತರಿಕ್ಷಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಅಂತರಿಕ್ಷಕ್ಷಿತ್ಯಂತರಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮಾ ಅಸ್ಮೈ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮೈ ಲೋಕಸ್ಪೃತ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮಾ ಅಸ್ಮೈ ಲೋಕಂ ಲೋಕಮಸ್ಮೈ ಯಜಮಾನ ಯಜಮಾನ ಯಾಸ್ಮೈ ಲೋಕಂ ಲೋಕಮಸ್ಮೈ ಯಜಮಾನ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯಾಸ್ಮಾ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ದೇಹಿ ದೇಹಿ ಯಜಮಾನಾಯಾಸ್ಮಾ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ದೇಹಿ ಯಜಮಾನಾಯ ದೇಹಿ ದೇಹಿ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯ ದೇಹಿ ನಮೋ ನಮೋ ದೇಹಿ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯ ದೇಹಿ ನಮಃ ದೇಹಿ ನಮೋ ನಮೋ ದೇಹಿ ದೇಹಿ ನಮಃ ಸೂರ್ಯಾಯ ಸೂರ್ಯಾಯ ನಮೋ ದೇಹಿ ದೇಹಿ ನಮಃ ಸೂರ್ಯಾಯ ನಮಃ ಸೂರ್ಯಾಯ ಸೂರ್ಯಾಯ ನಮೋ ನಮಃ ಸೂರ್ಯಾಯ ದಿವಿಕ್ಷಿತೆ ದಿವಿಕ್ಷಿತೆ ಸೂರ್ಯಾಯ ನಮೋ ನಮಃ ಸೂರ್ಯಾಯ ದಿವಿಕ್ಷಿತೆ ಸೂರ್ಯಾಯ ದಿವಿಕ್ಷಿತೆ ದಿವಿಕ್ಷಿತೆ ಸೂರ್ಯಾಯ ಸೂರ್ಯಾಯ ದಿವಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ದಿವಿಕ್ಷಿತೆ ಸೂರ್ಯಾಯ ಸೂರ್ಯಾಯ ದಿವಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ದಿವಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ದಿವಿಕ್ಷಿತೆ ದಿವಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ದಿವಿಕ್ಷಿತೆ ದಿವಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ದಿವಿಕ್ಷಿತರಿತಿ ದಿವಿಕ್ಷಿತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಂ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮಾ ಅಸ್ಮೈ ಲೋಕಂ ಲೋಕಸ್ಪೃತೆ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮೈ ಲೋಕಸ್ಪೃತರಿತಿ ಲೋಕಸ್ಪೃತೆ ಲೋಕಮಸ್ಮಾ ಅಸ್ಮೈ ಲೋಕಂ ಲೋಕಮಸ್ಮೈ ಯಜಮಾನ ಯಜಮಾನ ಯಾಸ್ಮೈ ಲೋಕಂ ಲೋಕಮಸ್ಮೈ ಯಜಮಾನ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯಾಸ್ಮಾ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ದೇಹಿ ದೇಹಿ ಯಜಮಾನಾಯಾಸ್ಮಾ ಅಸ್ಮೈ ಯಜಮಾನಾಯ ದೇಹಿ ಯಜಮಾನಾಯ ದೇಹಿ ದೇಹಿ ಯಜಮಾನಾಯ ಯಜಮಾನಾಯ ದೇಹಿ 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 ನಮಸ್ಕಾರೋತಿ ನಮಸ್ಕಾರೋ ಹಿ ಪಿತೃಣಾ
Blessings from Sama Vedic Pandits. Oh.
गतिः येषा गतिः येतादामृतम् Yeah.
Ah, Vita,
Blessings from Atharva Vedic Pandits. Oh.
कल्पयन्ति महतौ वधूमेव विश्वरूपा हस्ताकृतां चिकित्सवाः सारादेत्वपानुदामयेन शीर्षण्वतेन स्वती कर्णिनी कृत्याकृता सम्भ्रता विश्वरूपा सारादेत्वपानुदामयेन शूद्रकृता राजकृता स्त्रीकृता ब्रह्मभिः कृता ज्यायापत्यानुत्येव कर्तारं वन्वृच्छतो अनया हमोषध्या सर्वा कृत्यादोदृशम् यां क्षेत्रे चक्रुर्याङ्गोषयां वा ते पुरुषेषु अघमस्त्वघकृते शपथः शपथीयते प्रत्यक्प्रतिप्रहिण्मो यथा कृत्याकृतं हनत् प्रतीचीनाङ्गिरसोऽध्यक्षो नः पुरोहितः प्रतीचीर्कृत्या आकृत्यामोन्कृत्याकृतो जहि यस्त्वोवाच परेहेति प्रतिकूलमुदाह्यम् तं कृत्येऽभिनिवर्तस्व मास्मानिच्छो अनागसाः यस्ते परोंसि सन्नधौ रथस्येवर्भुर्धिया तं गच्छ तत्र तेयानमज्ञादस्तेयं जनाः ये त्वा कृत्वा लेभिरे विद्वदाभिचारिणाः संवीरं कृत्या दूषणं प्रतिभत्मपूनः सरं तेन त्वा स्नपयामसि यद्दुर्भगां प्रश्नापितां मृतवत्सामुपेयिमा अवैतु सर्वं मत्पापं द्रवीणं वोपतिष्ठतो यत्ते पितृभ्यो दधातो यज्ञे वा न जगृहो सन्देश्यात् सर्वस्मात् पापादिमामुञ्चन्त्वत्कोषधीः देवैन सात्पित्र्यान्नामग्राहात् सन्देश्यादभिनिष्कृतात् कुञ्चन्तु त्वा वीरुधो वीर्येण ब्रह्मणऋग्भिः पयसृषीणाम् यथा वातश्चापयति भूम्या रेणुमन्तरिक्षाच्छाभ्यम् एवावत्सर्वम् दुर्भूतम् ब्रह्मानुत्तमपायति अपक्रामनादति विनद्धागर्दभिव कर्त्रेन्नक्षस्वेतो लुप्ता ब्रह्मणा वीर्यावता अयम् बन्धा कृत्येति त्वा नयामोऽभिप्रहीताम् मृदि त्वा प्रहिन्नः तेनाभियाहि बन्धत्यनस्वतीव वाहिनी विश्वरूपाकुरूटिणी पदाख्ये ज्योतिरपाथन्ते अर्वागन्यत्रा स्मदया नाकृणुष्व परेणेहि नवतिन्नाव्या आदि दुर्गा श्रोत्यामाक्षणिष्ठाः परेहि पाद इव वृक्षान्निवेणीः पादयमागामश्वम् पुरोषमुच्छीशयेषाम् कर्तृन्निवृत्तेत कृत्ये प्रधास्त्वाय बोधया यान्ते बर्हिषियां श्वासाले क्षेत्रे कृत्याम् वा लघम् वा निजघ्नुः अग्नौ वा त्वागार्हावत्येऽभिचेरुः पाकम् सन्तम् धीरातरा अनागसम् उपाहृतमनोबुद्धम् निखातम् वैरम् सार्यन्वाविदामकर्त्रम् तदेतयताभृतम् तत्राश्वर्यमिवर्तताम् हन्तो गत्याकृतः प्रजा
स्वायसासयस्सन्तिनो गृहे विद्वाते कृत्ये तिधापरोऽंसि उत्तिष्ठैव परे हितोज्ञादे किमिहेच्छसि ग्रीवास्ते कृत्ये पादौ चापि कस्यामि निद्रावा इन्द्राग्ने अस्मान् रक्षतायौ प्रजानां प्रजावते सोमो राजाधिपाग्रीडिता च भूतस्य नः पतयो मृडयन्तो अवा सर्वा वस्यतां पापकृते कृत्याकृते दुःश्रुते विद्युतं देवहेतिम् यद्धेयसद्विपदे चतुष्पदे कृत्या कृता संभ्रता विश्वरूपा सेतो ओष्टापदे भूत्वा पुनः परे हिदुच्छुने अभ्याक्ताक्ता स्वरङ्गता सर्वं भरन्ति दुरितं परेः जानीहि कृत्ये कर्तारम् दुहितेव पितरम् स्वम् परेः कृत्ये मातिष्ठो विद्धस्येव पदन्नाय मृगः स मृगयस्त्वन्नात्वानि कर्तुमर्हति उदहन्ति पूर्वासिनम् प्रत्यादाय परयिष्वा उत पूर्वस्य निघ्नतो निहन्त्य परः प्रति एतद्धि शृणु मे वचोते यदा ये यथा यस्त्वाचकारतम् प्रति अनागो हत्या वै भीमागत्ये मानो कामश्वम् पुरोषम् वधे यत्र यत्रासि निहितारतस्तोत्थापयामसि पर्णाल्लगेयसे भवा यदिस्तदमसावृता जालेन विहिता इव सर्वाः सल्लोप्येतः कृत्याः पुनः कर्त्रे प्रहिण्मसि कृत्याकृतोऽवलविनोऽभिनिष्कारिणः प्रजा मृणीहि कृत्ये मोक्षे सोमोऽन्कृत्याकृतो जहि यथा सूर्यो मुच्यते तमसस्परिरात्रिम् जहाश्चेतून् एवाहम् सर्वम् दुर्भूतम् कर्त्रम् कृत्याकृता मृगम् हस्ते वरजो दुरितम् जहामि भवा सर्वो मृणतम् माभियातम् भूतापते पशुपते नमो वाम् प्रतिहिता मायताम् मा विश्राष्टम् मा नो हिंसिष्टम् द्विपदो मा चतुष्पदः सुने क्रोष्टे मा शरीराणि कर्ता मलिक्लवेभ्यो गृध्रेभ्यो ये च कृष्णा विश्ववाः पक्षीतास्ते पशुपदेवयांसिते विकसे मा वेदन्ता क्रन्दाय ते प्राणायजाश्च ते भवरोपायः नमस्ते रुद्रकण्वः सहस्राक्षायामर्त्या पुरस्तात्ते नमः कृण्व उत्तरादधरादुता अभिवर्गाद्विवस्पर्यम् दलिक्षाय ते नमः मुखाय ते पशुपते यानि चक्षोऽंसिते भवा त्वचे रूपाय सन्दृशे प्रतीचीनाय ते नमः अङ्गेभ्यस्त उदराय जिह्वाय आस्याय ते दध्यो गन्धाय ते नमः हस्तानीलाशिखण्डेन सहस्राक्षेण वाजिना रुद्रेणार्थगघातिना ते नमः समरामहे सनो भवः परिवृणक्तु विश्वदापाय वाग्ने परिवृणक्तु नो भवः मानाभिमानं स्तनमो अस्वस्मै चतुर्नमो अश्वगत्वो भवाय दशगत्वः पशुपते नमस्ते
तवे मे पञ्चा पशवो विभक्ता गावो अश्वा पुरुषा जावयाः तव शतस्रः प्रतिशस्तवद्यौस्तव प्रतिवेदमुग्रोर्वा अन्तरिक्षम् तवेदम् सर्वामात्मन्वद्यत् प्राणत्रेधिवी मनो उरुः कोशो वसुधानस्तवायै यस्मिन् निवा विश्वा भुवानान्यन्तः सरा मृडपशुपते नमस्ते परक्रोस्वारोऽभिभाश्वार परोऽयम् त्वखरुतो विगेष्यः धनुर्बिभर्षि हरितम् हिरण्ययम् सहस्रद्विशतवादिम् शिखण्डिन् रुद्रस्येषुश्चरति देव हेतिस्तस्यै नमो यदमस्याम् दिशि इतः योऽभियातो निरजाते त्वाम् रुद्रनिचिकीर्षति पश्चादनुप्रयुङ्क्षेतम् विद्धस्य पदनीरीव भवा रुद्रौ सयुजा संविधानुभा उग्रौ चारतो वीर्याय आभ्यान् नमो यतमस्याम् दिशि इदः नमस्ते स्वायते नमो अस्तु परायते नमस्ते रुद्रतिष्ठादासीना ज्योतते नमः नमः सायन्नमः प्रातर्नमो रात्र्या नमो दिवा भवाय च सर्वाय शोभाभ्यामकरम् नमः सहस्राक्षमाधिपश्यम् पुरस्ताद्रुद्रमस्यम् तम् बहुधा विपश्चितम् गोपारामजिह्वयेयमानम् श्यावाश्वम् कृष्णमसीतम् मृळन्तम् भीमम् रथम् केशिनः पादयन्तम् पूर्वे प्रतीमो नमो अस्त्वस्मै मानो विश्रावत्यम् देवहेतिम् मानक्रुधः पशुपते नमस्ते अन्यत्रास्मद्दिव्याम् शाखाम् विदो नो मानो अहिंसेरधीनो ब्रूहि परिणो वृङ्धिमा क्रोधः त्वया समारामहे मानो गोषु पुरोषेषु माग्रेधो न अजाविषो अन्यत्राग्रविवर्तयपि आरूणाम् प्रजाञ्जाहि यस्य तक्माकाशीकाहेतिरेकमश्वस्य वृषाणग्रम् दयेति अभिपूर्वम् निर्णयते नमो अस्त्वस्मै योऽन्तरिक्षे तिष्ठति विष्टाभितो यद्वनः प्रमृणम् देव पीयोन तस्मै नमो यशमिष्वारीभिः तुभ्यामारण्या पशवो मृगावने हिता हंसा सुवर्णाशगुणावयांसि तवा यक्षम् पाशुपते अप्स्वा अन्तस्तुभ्यम् क्षरन्ति दिव्यावो वृधे शृंसुमारा अजगराः पूरीकया दशामत्स्यानदसायेभ्यो अस्यासि ते दूरम् न पारिष्ठास्ति ते भव सद्यः सर्वान् परे पश्यसि भूमिम् पूर्वस्माद्धम् स्युत्तरस्मिन् समुद्रे मानो रुद्रतक्मनामाविषेण मानः संस्रा दिव्येनाग्निना अन्यत्रास्मद्विद्युतम् पातयिता भवो दिवो भव येष पृथिव्या भव आपप्रभुर्वा अन्तरिक्षम् तस्यै नमो यतमस्याम् दिशि इतः भवराजन्यजमानाय मृडपशूनाम् हिपशुपदर्पभूथा श्रद्धादिसन्ति देवाय इति चतुष्पदे द्विपदेऽस्य मृडा मानो महान्तमुदमानो अर्भकम् मानो वहन्तमुदमानो भक्षतः
आनाहिंसे पितरं मातरं च स्वां तन्वं रुद्रमारेषो नः रुद्रस्य लवकारेभ्यो संसोक्तगिलेभ्यः इदं महास्येभ्यश्वभ्यो अकरं नमः नमस्ते घोषिणीभ्यो नमस्ते केशिणीभ्यः नमो नमस्कृताभ्यो नमः सम्भुञ्जतेभ्यः नमस्ते देवसेनाभ्य स्वस्तिनो अभयञ्जनः शान्ताद्यो शान्ता पृथिवी शान्तमिदमुर्वा अन्तरिक्षम् शान्तावो धन्वतीरापशान्तानः सन्तोषधीः शान्तानि पूर्वरूपाणि शान्तन्नो अस्तु कृताकृतम् शान्तम् भोगम् च भव्यम् च सर्वमेव शमस्तु नः यज्ञेन बोधया आयुः प्राणम् प्रजाम् पशून् कीर्तियजमानम् च वर्धय अस्यानो अद्रुहो अवद्यवत्यावुन्ने क्षत्रियोमस्य यच्छन् को यज्ञका भक्वमुहूर्षे का भक्वो देवेषु भनुते दीर्घ